यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रूक्षैः नादैः समुद्वेचित सर्वलोकः भवद्विलोकावधिगोपवाडीं प्रमर्द्य पापः पुनरापतत्वाम् तार्क्ष्यार्पिताङ्ग्रस्तव साक्ष्य एषः शिक्षेपवक्षो भुवि नामपादम् भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रभञ्जयन्नस्य खुराञ्जलं द्राक् अमुं च चिक्षेपित दूरदूरम् सम्मूर्छितोऽपि यदि मूर्छितेन क्रोधोष्मणा घातितुमादृतस्त्वाम् त्वं वाहदण्डे कृतदिश्च वाहादण्डं न्यदास्तस्य मुखे तदानीम् अद्वृद्धिरुद्धश्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशोऽसुराणां प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुः केशवनामधेयम् कंसायते शौरिसुतत्वमुक्त्वा तं तद्वदोक्तं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननान्दे नीलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्दमायो व्योमाभिदो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वापि दधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवं विदेशाद्भुतकेलिभेदैः आनन्दमूर्छामतुलाम्ब्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेशपायाः सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द